श्रीगणेशाय नमः। अथ श्रीगणपति अथर्वशीर्षा। हरिः ओं। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वम् अवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तवमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते। स सर्वविघ्नैर्न बाध्यते। स सर्वतः सुखमेधते। स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो पापः अपापो भवति। सर्वत्राधीयानोपविघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नं जपति स विद्यावान् भवति। इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति। स मेधावान् भवति।
यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। अथ श्री देवाकृतं संकष्टनाशनं गणेश स्तोत्रम्। देवा ऊचुः नमो नमस्ते परमार्थरूप, नमो नमस्ते खिलकारणाय, नमो नमस्ते खिलकारकाय, सर्वेन्द्रियाणामधिवासिनेऽपि नमो नमो भूतमयाय तेस्तु, नमो नमो भूतकृते सुरेश, नमो नमः सर्वधियां प्रबोध, नमो नमो विश्वलयोद्भवाय, नमो नमो विश्वभृतेऽखिलेश, नमो नमः कारणकारणाय, नमो नमो वेदविदामदृश्य, नमो नमः सर्ववरप्रदाय, नमो नमो वाग्विचारभूत, नमो नमो विघ्ननिवारणाय, नमो नमो भक्तमनोरथघ्न, नमो नमो भक्तमनोरथज्ञ, नमो नमो भक्तमनोरथेश, नमो नमो विश्वविधानदक्ष, नमो नमो दैत्यविनाशहेतो, नमो नमः संकटनाशकाय, नमो नमः कारुणिकोत्तमाय, नमो नमो ज्ञानमयाय तेस्तु, नमो नमो ज्ञानविनाशनाय, नमो नमो भक्तविभूतिदाय, नमो नमो भक्तविभूतिहन्त्रे, नमो नमो भक्तविमोचनाय, नमो नमो भक्तविबन्धनाय, नमो नमस्ते प्रविभक्तमूर्ते, नमो नमस्तत्त्वविबोधकाय, नमो नमस्तत्त्वविदुत्तमाय, नमो नमस्ते खिलकर्मसाक्षिणे, नमो नमस्ते गुणनायकाय। ब्रह्मोवाच एवं स्तुतः सुरैर्देवो द्विरदानन ईश्वरः, उवाच परमप्रीतो हर्षयत् सुरसत्तमान्। गणेश उवाच स्तोत्रेण तपसा चैव सुराः सन्तुष्टिमागतः, ददामि सकलाभीष्टं तद्वृणुध्वं सुरेश्वराः। देवा ऊचुः यदि तुष्टोऽसि देवेश त्रिपुरं जहि दानवं, सर्वेषामधिकारान्नो गृहीत्वा यस्तु तिष्ठति, त्वयैवास्याभयं दत्तं सर्वामरसमूहतः। अतः स्म सङ्कटं प्राप्ताः सङ्कटान्मोचयाशु नः, त्वामेव शरणं प्राप्ता एष एव वरो हि नः। गणेश उवाच वारयिष्ये भयं सर्वं तस्माद्घोरतराधिवः, भवत्कृतमिदं स्तोत्रम् अतिप्रीतिकरं मम, सङ्कष्टनाशनमिति विख्यातं च भविष्यति। पठतां शृण्वतां चैव सर्वकामप्रदं नृणां, त्रिसन्ध्यं यः पठेदेतत् सङ्कष्टं नाप्नुयात् क्वचित्। अथ श्री पंचमुखी हनुमान हृदय स्तोत्रम्। श्री सीतारामचन्द्राभ्यां नमः। ओम अस्य श्री पंचवक्त्र हनुमत् हृदय स्तोत्रमन्त्रस्य भगवान् श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्री पंचवक्त्र हनुमान् देवता। ओम बीजं रुद्रमूर्तये इति शक्तिः स्वाहा कीलकं श्री पंचवक्त्र हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिन्यासः। ओम ह्रां अंजनासुताय
अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ ह्रूं वायुपुत्राय मध्यमाभ्यां नमः। ॐ ह्रैं अग्निगर्भाय अनामिकाभ्यां नमः। ॐ ह्रौं रामदूताय कनिष्ठिकाभ्यां नमः। ॐ ह्रः पञ्चवक्त्रहनुमते करतलकरपृष्ठाभ्यां नमः इति करन्यासः। ॐ ह्रां अञ्जनासुताय हृदयाय नमः। ॐ ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ॐ ह्रूं वायुपुत्राय शिखायै वषट्। ॐ ह्रैं अग्निगर्भाय कवचाय हुम्। ॐ ह्रौं रामदूताय नेत्रत्रयाय वषट्। ॐ ह्रः पञ्चवक्त्रहनुमते अस्त्राय फट् इति हृदयादि षडङ्गन्यासः। ॐ भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहं देवेन्द्रप्रमुखैः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् इति ध्यानम्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीतासन्तोषकर्ण नमो राघवकिङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवसु संसेव्य मुनिसङ्घ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थकाममोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र वन्द्य भगवन् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोऽस्तुते। श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते
सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं शाम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीगणपति हनुमद्देवार्पणमस्तु। अथ श्री गणपति अथर्वशीर्षा हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्रितगायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति
चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। अथ श्री देवाकृतं संकष्टनाशनं गणेश स्तोत्रम्। देवा ऊचुः नमो नमस्ते परमार्थरूप नमो नमस्ते खिलकारणाय नमो नमस्ते खिलकारकाय सर्वेन्द्रियाणामधिवासिनेऽपि नमो नमो भूतमयाय तेस्तु नमो नमो भूतकृते सुरेश नमो नमः सर्वधियां प्रबोध नमो नमो विश्वलयोद्भवाय नमो नमो विश्वभृतेऽखिलेश नमो नमः कारणकारणाय नमो नमो वेदविदामदृश्य नमो नमः सर्ववरप्रदाय नमो नमो वाग्विचारभूत नमो नमो विघ्ननिवारणाय नमो नमो भक्तमनोरथघ्न नमो नमो भक्तमनोरथज्ञ नमो नमो भक्तमनोरथेश नमो नमो विश्वविधानदक्ष नमो नमो दैत्यविनाशहेतो नमो नमः संकटनाशकाय नमो नमः कारुणिकोत्तमाय नमो नमो ज्ञानमयाय तेस्तु नमो नमो ज्ञानविनाशनाय नमो नमो भक्तविभूतिदाय नमो नमो भक्तविभूतिहन्त्रे नमो नमो भक्तविमोचनाय नमो नमो भक्तविबन्धनाय नमो नमस्ते प्रविभक्तमूर्ते नमो नमस्तत्त्वविबोधकाय नमो नमस्तत्त्वविदुत्तमाय नमो नमस्ते खिलकर्मसाक्षिणे नमो नमस्ते गुणनायकाय। ब्रह्मोवाच एवं स्तुतः सुरैर्देवो द्विरदानन ईश्वरः उवाच परमप्रीतो हर्षयत् सुरसत्तमान्। गणेश उवाच स्तोत्रेण तपसा चैव सुराः सन्तुष्टिमागतः ददामि सकलाभीष्टं तद्वृणुध्वं सुरेश्वराः। देवा ऊचुः यदि तुष्टोऽसि देवेश त्रिपुरं जहि दानवं सर्वेषामधिकारान्नो गृहीत्वा यस्तु तिष्ठति त्वयैवास्याभयं दत्तं सर्वामरसमूहतः। अतः स्म सङ्कटं प्राप्ताः सङ्कटान्मोचयाशु नः त्वामेव शरणं प्राप्ता एष एव वरो हि नः। गणेश उवाच वारयिष्ये भयं सर्वं तस्माद्घोरतराधिवः भवत्कृतमिदं स्तोत्रम् अतिप्रीतिकरं मम सङ्कष्टनाशनमिति विख्यातं च भविष्यति। पठतां शृण्वतां चैव सर्वकामप्रदं नृणां त्रिसन्ध्यं यः पठेदेतत् सङ्कष्टं नाप्नुयात् क्वचित्। अथ श्री पंचमुखी हनुमान हृदय स्तोत्रम्। श्री सीतारामचन्द्राभ्यां नमः। ओम अस्य श्री पंचवक्त्र हनुमत् हृदय स्तोत्रमन्त्रस्य भगवान् श्रीरामचन्द्र ऋषिः
अनुष्टुप् छन्दः श्रीपञ्चवक्त्र हनुमान् देवता। ॐ बीजं रुद्रमूर्तये इति शक्तिः स्वाहा कीलकं श्रीपञ्चवक्त्र हनुमद्देवता प्रसादसिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिन्यासः। ॐ ह्रां अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ ह्रूं वायुपुत्राय मध्यमाभ्यां नमः। ॐ ह्रैं अग्निगर्भाय अनामिकाभ्यां नमः। ॐ ह्रौं रामदूताय कनिष्ठिकाभ्यां नमः। ॐ ह्रः पञ्चवक्त्रहनुमते करतलकरपृष्ठाभ्यां नमः इति करन्यासः। ॐ ह्रां अञ्जनासुताय हृदयाय नमः। ॐ ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ॐ ह्रूं वायुपुत्राय शिखायै वषट्। ॐ ह्रैं अग्निगर्भाय कवचाय हुं। ॐ ह्रौं रामदूताय नेत्रत्रयाय वषट्। ॐ ह्रः पञ्चवक्त्रहनुमते अस्त्राय फट् इति हृदयादि षडङ्गन्यासः। ॐ भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखैः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् इति ध्यानम्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रहहर नमो वरसौम्यमुखेक्षण सर्वदेवसु संसेव्य मुनिसंघ नमस्कृत अर्जुनध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थकाम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र वन्द्य भगवन् आहतासुरनायक भक्तकल्प महाभुज भूतबेतालनाशक दुष्टग्रहहरानन्त वासुदेव नमोस्तुते श्रीरामकार्ये चतुर पार्वती गर्भसंभव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं
क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत् अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं शाम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीगणपति हनुमद्देवार्पणमस्तु। अथ श्री गणपति अथर्वशीर्षा हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्रितगायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति
धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ओम शांति शांति शांति। अथ श्री देवाकृतं संकष्टनाशनं गणेश स्तोत्रम्। देवा ऊचुः नमो नमस्ते परमार्थरूप नमो नमस्ते खिलकारणाय नमो नमस्ते खिलकारकाय सर्वेन्द्रियाणामधिवासिनेऽपि नमो नमो भूतमयाय तेस्तु नमो नमो भूतकृते सुरेश नमो नमः सर्वधियां प्रबोध नमो नमो विश्वलयोद्भवाय नमो नमो विश्वभृतेऽखिलेश नमो नमः कारणकारणाय नमो नमो वेदविदामदृश्य नमो नमः सर्ववरप्रदाय नमो नमो वाग्विचारभूत नमो नमो विघ्ननिवारणाय नमो नमो भक्तमनोरथघ्न नमो नमो भक्तमनोरथज्ञ नमो नमो भक्तमनोरथेश नमो नमो विश्वविधानदक्ष नमो नमो दैत्यविनाशहेतो नमो नमः संकटनाशकाय नमो नमः कारुणिकोत्तमाय नमो नमो ज्ञानमयाय तेस्तु नमो नमो ज्ञानविनाशनाय नमो नमो भक्तविभूतिदाय नमो नमो भक्तविभूतिहन्त्रे नमो नमो भक्तविमोचनाय नमो नमो भक्तविबन्धनाय नमो नमस्ते प्रविभक्तमूर्ते नमो नमस्तत्त्वविबोधकाय नमो नमस्तत्त्वविदुत्तमाय नमो नमस्ते खिलकर्मसाक्षिणे नमो नमस्ते गुणनायकाय ब्रह्मोवाच एवं स्तुतः सुरैर्देवो द्विरदानन ईश्वरः उवाच परमप्रीतो हर्षयत् सुरसत्तमान् गणेश उवाच स्तोत्रेण तपसा चैव सुराः सन्तुष्टिमागतः ददामि सकलाभीष्टं तद्वृणुध्वं सुरेश्वराः देवा ऊचुः यदि तुष्टोऽसि देवेश त्रिपुरं जहि दानवं सर्वेषामधिकारान्नो गृहीत्वा यस्तु तिष्ठति त्वयैवास्याभयं दत्तं सर्वामरसमूहतः अतः स्म सङ्कटं प्राप्ताः सङ्कटान्मोचयाशु नः त्वामेव शरणं प्राप्ता एष एव वरो हि नः गणेश उवाच वारयिष्ये भयं सर्वं तस्माद्घोरतराधिवः भवत्कृतमिदं स्तोत्रम् अतिप्रीतिकरं मम सङ्कष्टनाशनमिति विख्यातं च भविष्यति पठतां शृण्वतां चैव सर्वकामप्रदं नृणां त्रिसन्ध्यं यः पठेदेतत्
संकष्टं नाप्नुयात् क्वचित्। अथ श्री पंचमुखी हनुमान हृदय स्तोत्रम्। श्री सीतारामचंद्राभ्यां नमः। ओम अस्य श्री पंचवक्त्र हनुमत् हृदय स्तोत्र मंत्रस्य भगवान् श्रीरामचंद्र ऋषिः अनुष्टुप् छन्दः श्री पंचवक्त्र हनुमान देवता। ओम बीजं रुद्रमूर्तये इति शक्तिः स्वाहा कीलकं श्री पंचवक्त्र हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिन्यासः। ओम ह्रां अंजनासुताय अंगुष्ठाभ्यां नमः। ओम ह्रीं रुद्रमूर्तये तर्जनीभ्यां नमः। ओम ह्रूं वायुपुत्राय मध्यमाभ्यां नमः। ओम ह्रैं अग्निगर्भाय अनामिकाभ्यां नमः। ओम ह्रौं रामदूताय कनिष्ठिकाभ्यां नमः। ओम ह्रः पंचवक्त्र हनुमते करतलकरपृष्ठाभ्यां नमः इति करन्यासः। ओम ह्रां अंजनासुताय हृदयाय नमः। ओम ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ओम ह्रूं वायुपुत्राय शिखायै वषट्। ओम ह्रैं अग्निगर्भाय कवचाय हुम्। ओम ह्रौं रामदूताय नेत्रत्रयाय वषट्। ओम ह्रः पंचवक्त्र हनुमते अस्त्राय फट् इति हृदयादि षडङ्गन्यासः। ओम भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखैः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् इति ध्यानम्। ओम नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रहहर नमो वरसौम्यमुखीक्षण सर्वदेवसु संसेव्य मुनिसंघ नमस्कृत अर्जुन ध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र वन्द्य भगवन् आहतासुर नायक भक्तकल्प महाभुज भूतबेताल नाशक दुष्टग्रहहरानन्त वासुदेव नमोस्तुते श्रीराम कार्ये चतुर पार्वती गर्भसंभव नमः पंपावनचर ऋष्यमूककृतालय धान्यमाली शापहर कालनेमिनिबर्हण सुवरचला प्राणनाथ रामचंद्रपरायण नमो वर्गस्वरूपाय वर्णनीय गुणोदय
वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं शाम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। श्रीगणपति हनुमद्देवार्पणमस्तु। अथ श्री गणपति अथर्वशीर्षा। हरिः ओम्। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते
स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। अथ श्री देवाकृतं संकष्टनाशनं गणेश स्तोत्रम्। देवा ऊचुः नमो नमस्ते परमार्थरूप नमो नमस्ते खिलकारणाय नमो नमस्ते खिलकारकाय सर्वेन्द्रियाणामधिवासिनेऽपि नमो नमो भूतमयाय तेस्तु नमो नमो भूतकृते सुरेश नमो नमः सर्वधियां प्रबोध नमो नमो विश्वलयोद्भवाय नमो नमो विश्वभृतेऽखिलेश नमो नमः कारणकारणाय नमो नमो वेदविदामदृश्य नमो नमः सर्ववरप्रदाय नमो नमो वाग्विचारभूत नमो नमो विघ्ननिवारणाय नमो नमो भक्तमनोरथघ्न नमो नमो भक्तमनोरथज्ञ नमो नमो भक्तमनोरथेश नमो नमो विश्वविधानदक्ष नमो नमो दैत्यविनाशहेतो नमो नमः सङ्कटनाशकाय नमो नमः कारुणिकोत्तमाय नमो नमो ज्ञानमयाय तेस्तु नमो नमो ज्ञानविनाशनाय नमो नमो भक्तविभूतिदाय नमो नमो भक्तविभूतिहन्त्रे नमो नमो भक्तविमोचनाय नमो नमो भक्तविबन्धनाय नमो नमस्ते प्रविभक्तमूर्ते नमो नमस्तत्त्वविबोधकाय नमो नमस्तत्त्वविदुत्तमाय नमो नमस्ते खिलकर्मसाक्षिणे नमो नमस्ते गुणनायकाय ब्रह्मोवाच एवं स्तुतः सुरैर्देवो द्विरदानन ईश्वरः उवाच परमप्रीतो हर्षयत् सुरसत्तमान् गणेश उवाच स्तोत्रेण तपसा चैव सुराः सन्तुष्टिमागतः ददामि सकलाभीष्टं तद्वृणुध्वं सुरेश्वराः देवा ऊचुः यदि तुष्टोऽसि देवेश त्रिपुरं जहि दानवं सर्वेषामधिकारान्नो गृहीत्वा यस्तु तिष्ठति त्वयैवास्याभयं दत्तं सर्वामरसमूहतः अतः स्म सङ्कटं प्राप्ताः सङ्कटान्मोचयाशु नः त्वामेव शरणं प्राप्ता एष एव वरो हि नः
गणेश उवाच वारयिष्ये भयं सर्वं तस्माद्घोरतराधिवः भवत्कृतमिदं स्तोत्रम् अतिप्रीतिकरं मम सङ्कष्टनाशनमिति विख्यातं च भविष्यति पठतां शृण्वतां चैव सर्वकामप्रदं नृणां त्रिसन्ध्यं यः पठेदेतत् सङ्कष्टं नाप्नुयात् क्वचित्। अथ श्री पंचमुखी हनुमान हृदय स्तोत्रम्। श्री सीतारामचन्द्राभ्यां नमः। ओम अस्य श्री पंचवक्त्र हनुमत हृदय स्तोत्र मंत्रस्य भगवान श्रीरामचंद्र ऋषिः अनुष्टुप् छन्दः श्री पंचवक्त्र हनुमान देवता। ओम बीजं रुद्रमूर्तये इति शक्तिः स्वाहा कीलकं श्री पंचवक्त्र हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिन्यासः। ओम ह्रां अंजनासुताय अंगुष्ठाभ्यां नमः। ओम ह्रीं रुद्रमूर्तये तर्जनीभ्यां नमः। ओम ह्रूं वायुपुत्राय मध्यमाभ्यां नमः। ओम ह्रैं अग्निगर्भाय अनामिकाभ्यां नमः। ओम ह्रौं रामदूताय कनिष्ठिकाभ्यां नमः। ओम ह्रः पंचवक्त्र हनुमते करतलकरपृष्ठाभ्यां नमः इति करन्यासः। ओम ह्रां अंजनासुताय हृदयाय नमः। ओम ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ओम ह्रूं वायुपुत्राय शिखायै वषट्। ओम ह्रैं अग्निगर्भाय कवचाय हुम्। ओम ह्रौं रामदूताय नेत्रत्रयाय वषट्। ओम ह्रः पंचवक्त्र हनुमते अस्त्राय फट् इति हृदयादि षडङ्गन्यासः। ओम भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखैः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् इति ध्यानम्। ओम नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रहहर नमो वरसौम्यमुखे क्षण सर्वदेवसु संसेव्य मुनिसंघ नमस्कृत अर्जुन ध्वज संवास कृष्णार्जुन सुपूजित धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र वन्द्य भगवन् आहतासुर नायक भक्तकल्प महाभुज भूतबेताल नाशक दुष्टग्रहहरानन्त वासुदेव नमोस्तुते।
श्रीरामकार्ये चतुर पार्वती गर्भसम्भव नमः पम्पावनचर ऋष्यमूककृतालय धान्यमालीशापहर कालनेमिनिबर्हण सुवर्चला प्राणनाथ रामचन्द्रपरायण नमो वर्गस्वरूपाय वर्णनीयगुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत् अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं शाम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीगणपति हनुमद्देवार्पणमस्तु। अथ श्रीगणपति अथर्वशीर्षा हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं
स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ओम शांति शांति शांति। अथ श्री देवाकृतं संकष्टनाशनं गणेश स्तोत्रम्। देवा ऊचुः नमो नमस्ते परमार्थरूप नमो नमस्ते खिलकारणाय नमो नमस्ते खिलकारकाय सर्वेन्द्रियाणामधिवासिनेऽपि नमो नमो भूतमयाय तेस्तु नमो नमो भूतकृते सुरेश नमो नमः सर्वधियां प्रबोध नमो नमो विश्वलयोद्भवाय नमो नमो विश्वभृतेऽखिलेश नमो नमः कारणकारणाय नमो नमो वेदविदामदृश्य नमो नमः सर्ववरप्रदाय नमो नमो वाग्विचारभूत नमो नमो विघ्ननिवारणाय नमो नमो भक्तमनोरथघ्न नमो नमो भक्तमनोरथज्ञ नमो नमो भक्तमनोरथेश नमो नमो विश्वविधानदक्ष नमो नमो दैत्यविनाशहेतो नमो नमः संकटनाशकाय नमो नमः कारुणिकोत्तमाय नमो नमो ज्ञानमयाय तेस्तु नमो नमो ज्ञानविनाशनाय नमो नमो भक्तविभूतिदाय नमो नमो भक्तविभूतिहन्त्रे नमो नमो भक्तविमोचनाय नमो नमो भक्तविबन्धनाय नमो नमस्ते प्रविभक्तमूर्ते नमो नमस्तत्त्वविबोधकाय नमो नमस्तत्त्वविदुत्तमाय नमो नमस्ते खिलकर्मसाक्षिणे नमो नमस्ते गुणनायकाय ब्रह्मोवाच एवं स्तुतः सुरैर्देवो द्विरदानन ईश्वरः उवाच परमप्रीतो हर्षयत् सुरसत्तमान् गणेश उवाच स्तोत्रेण तपसा चैव सुराः सन्तुष्टिमागतः ददामि सकलाभीष्टं तद्वृणुध्वं सुरेश्वराः देवा ऊचुः यदि तुष्टोऽसि देवेश त्रिपुरं जहि दानवं
सर्वेषामधिकारान्नो गृहीत्वा यस्तु तिष्ठति त्वयैवास्याभयं दत्तं सर्वामरसमूहतः अतः स्म सङ्कटं प्राप्ताः सङ्कटान्मोचयाशु नः त्वामेव शरणं प्राप्ता एष एव वरो हि नः। गणेश उवाच वारयिष्ये भयं सर्वं तस्माद्घोरतराधिवः भवत्कृतमिदं स्तोत्रम् अतिप्रीतिकरं मम सङ्कष्टनाशनमिति विख्यातं च भविष्यति पठतां शृण्वतां चैव सर्वकामप्रदं नृणां त्रिसन्ध्यं यः पठेदेतत् सङ्कष्टं नाप्नुयात् क्वचित्। अथ श्री पंचमुखी हनुमान हृदय स्तोत्रम्। श्री सीतारामचन्द्राभ्यां नमः। ओम अस्य श्री पंचवक्त्र हनुमत् हृदय स्तोत्र मंत्रस्य भगवान् श्रीरामचंद्र ऋषिः अनुष्टुप् छन्दः श्री पंचवक्त्र हनुमान देवता। ओम बीजं रुद्रमूर्तये इति शक्तिः स्वाहा कीलकं श्री पंचवक्त्र हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिन्यासः। ओम ह्रां अंजनासुताय अंगुष्ठाभ्यां नमः। ओम ह्रीं रुद्रमूर्तये तर्जनीभ्यां नमः। ओम ह्रूं वायुपुत्राय मध्यमाभ्यां नमः। ओम ह्रैं अग्निगर्भाय अनामिकाभ्यां नमः। ओम ह्रौं रामदूताय कनिष्ठिकाभ्यां नमः। ओम ह्रः पंचवक्त्र हनुमते करतलकरपृष्ठाभ्यां नमः इति करन्यासः। ओम ह्रां अंजनासुताय हृदयाय नमः। ओम ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ओम ह्रूं वायुपुत्राय शिखायै वषट्। ओम ह्रैं अग्निगर्भाय कवचाय हुम्। ओम ह्रौं रामदूताय नेत्रत्रयाय वषट्। ओम ह्रः पंचवक्त्र हनुमते अस्त्राय फट् इति हृदयादि षडङ्गन्यासः। ओम भूर्भुवः स्वरोमिति दिग्बन्धः। अथ ध्यानम्। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखैः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् इति ध्यानम्। ओम नमो वायुपुत्राय पंचवक्त्राय ते नमः। नमोस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः सीतासन्तोषकर्ण नमो राघव किङ्कर सृष्टिप्रवर्तक नमो महास्थित नमो नमः कलाकाष्ठस्वरूपाय मास संवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनुद्भव नमः सुग्रीवसचिव सीतासन्तोषकारण समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः छायाग्रहहर नमो वरसौम्यमुखीक्षण सर्वदेवसु संसेव्य मुनिसंघ नमस्कृत अर्जुन ध्वज संवास कृष्णार्जुन सुपूजित
धर्मार्थ काम मोक्षाख्य पुरुषार्थ प्रवर्तक ब्रह्मास्त्र वन्द्य भगवन् आहतासुर नायक भक्त कल्प महाभुज भूत बेताल नाशक दुष्ट ग्रह हरानंत वासुदेव नमोस्तुते। श्रीराम कार्ये चतुर पार्वती गर्भ संभव नमः पंपावनचर ऋष्यमूक कृतालय धान्यमाली शापहर कालनेमि निबर्हण सुवरचला प्राणनाथ रामचंद्र परायण नमो वर्ग स्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत् अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम् इत्थं च कथितं पूर्वं शाम्बेन स्वप्रियां प्रति महर्षिर्गौतमात् पूर्वं मया प्राप्तमिदं मुने तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात् श्रीगणपति हनुमद्देवार्पणमस्तु।